गुरुचरणकमलेभ्यो नमः। हरिः ॐ। गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भाधाम त्वमजासि गर्भाधाम गायत्री तृष्टुब्जगत्यानुष्टुप्पन्त्यासाः बृहत्सुडीहा ककुप्सोचेभ्यः साम्यान्तु तव द्विपादाजास्यात्कुपादास्त्रिपादाजास्य खट्पादाः विच्छन्दाजाश्च सच्छन्दाः सूचेभ्यः साम्यान्तु तव सहस्तोमाः सह छन्दस आवृताः सह प्रमारिकायाः सप्तदेव्याः पूर्वेखां पन्थामनुदृश्यधीर अन्वालेभिरेर्थ्यो नरस्मिन् जज्जाग्रतो दूरमुदैति दैवं तदु सुप्तस्य तथैवेति दूरङ्गमं ज्योतिघं ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्य वसो मनि क्षीणो जज्ञे कृणमन्ति विदथे कुधीराः यदपूर्वं जक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतश्च ज्योतिरन्तरमृतं प्रजासु जसमान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भाग्यत्परिगृहीतममृतेन ब्रह्म येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु जिस्मिन् ऋचः साम जजो गुंखे जिस्मिन् प्रतिष्ठिता रथना भाविवाराः जिस्म्योश्चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरस्वानिमजन् मनुष्यान्नयनीयते वेशुभिर्वाजिन इव हृत्प्रतिष्ठन् जाताजिरञ्जाविष्ठन् तन्मे मनः शिवसङ्कल्पमस्तु। अथ प्रथमोऽध्यायः।